श्री दत्तात्रेय अष्टोत्तरशतनामावली। ॐ श्री दत्ताय नमः। ॐ देवदत्ताय नमः। ॐ ब्रह्मदत्ताय नमः। ॐ विष्णुदत्ताय नमः। ॐ शिवदत्ताय नमः। ॐ अत्रिदत्ताय नमः। ॐ आत्रेयाय नमः। ॐ अत्रिवरदाय नमः। ॐ अनसूयने नमः। ॐ अनसूयासूनवे नमः। ॐ अवधूताय नमः। ॐ धर्माय नमः। ॐ धर्मपरायणाय नमः। ॐ धर्मपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धिसेविताय नमः। ॐ गुरवे नमः। ॐ गुरुगम्याय नमः। ॐ गुरोर्गुरुतराय नमः। ॐ गरिष्ठाय नमः। ॐ वरिष्ठाय नमः। ॐ महेष्ठाय नमः। ॐ महात्मने नमः। ॐ योगाय नमः। ॐ योगगम्याय नमः। ॐ योगादेशकराय नमः। ॐ योगपतये नमः। ॐ योगीशाय नमः। ॐ योगाधीशाय नमः। ॐ योगपरायणाय नमः। ॐ योगध्येयाङ्घ्रिपङ्कजाय नमः। ॐ दिगम्बराय नमः। ॐ पीताम्बराय नमः। ॐ श्वेताम्बराय नमः। ॐ चित्राम्बराय नमः। ॐ बालाय नमः। ॐ बालवीर्याय नमः। ॐ कुमाराय नमः। ॐ किशोराय नमः। ॐ कन्दर्पमोहनाय नमः। ॐ अर्धाङ्गालिङ्गिताङ्गनाय नमः। ॐ सुरागाय नमः। ॐ विरागाय नमः। ॐ वीतरागाय नमः। ॐ अमृतवर्षिणी नमः। ॐ उग्राय नमः। ॐ अनुग्ररूपाय नमः। ॐ स्थविराय नमः। ॐ स्थवीयसे नमः। ॐ शान्ताय नमः। ॐ अघोराय नमः। ॐ गूढाय नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ एकवर्ताय नमः। ॐ अनेकवक्ताय नमः। ॐ द्विनेत्राय नमः। ॐ द्विभुजाय नमः। ॐ षड्भुजाय नमः। ॐ अक्षमालिने नमः। ॐ कमण्डलधारिणे नमः। ॐ शूलिने नमः। ॐ शङ्खिने नमः। ॐ गदिने नमः। ॐ डमरुधारिणे नमः। ॐ मुनये नमः। ॐ मौनिने नमः। ॐ श्रीनिरूपाय नमः। ॐ स्वरूपाय नमः। ॐ सहस्रशिरसे नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रबाहवे नमः। ॐ सहस्रायुधाय नमः। ॐ सहस्रपादाय नमः। ॐ सहस्रपद्मार्चिताय नमः। ॐ पद्महस्ताय नमः। ॐ पद्मपादाय नमः। ॐ पद्मनाभाय नमः। ॐ पद्ममालिने नमः। ॐ पद्मगर्भारुणाक्षाय नमः। ॐ पद्मकिञ्जल्कवर्चसे नमः। ॐ ज्ञानिने नमः। ॐ ज्ञानगम्याय नमः। ॐ ज्ञानविज्ञानमूर्तये नमः। ॐ ध्यानिने नमः। ॐ ध्याननिष्ठाय नमः। ॐ ध्यानस्तिमितमूर्तये नमः। ॐ धूलीधूसरिताङ्गाय नमः। ॐ चन्दनलिप्तमूर्तये नमः। ॐ भस्मोधूलितदेहाय नमः। ॐ दिव्यगन्धानुलेपिने नमः। ॐ प्रसन्नाय नमः। ॐ प्रमत्ताय नमः। ॐ प्रकृष्णार्थप्रदाय नमः। ॐ अष्टैश्वर्यप्रदाय नमः। ॐ वरदाय नमः। ॐ वरीयसे नमः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मरूपाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ विष्णवे नमः। ॐ विश्वरूपिणे नमः। ॐ दुःखवारिणे नमः। ॐ शङ्कराय नमः। ॐ आत्मने नमः। ॐ अन्तरात्मने नमः। ॐ परमात्मने नमः। इति श्री दत्तात्रेय अष्टोत्तरशतनामावली समाप्तः।